द्वितीय स्वर्गः नारदस्य तु तद्वाक्यं श्रुत्वा वाक्यविशारदः पूजयामास धर्मात्मा सह शिष्यो महामुनिं यथावत् पूजितस्तेन देवर्षि नारदस्तथा अपृच्छेवाभ्यनुज्ञातः स जगाम विहदसं यथावत् पूजितस्तेन देवर्षि नारदस्तथा आपृच्छेवाभ्यनुज्ञातः स जगाम विहायसं स मुहूर्तं गते तस्मिन् देवलोकं मुनिस्तदा जगाम तमसा तीरं जाह्नव्यस्तद्विदूरतः स तु तीरं समासाद्य तमसाया मुनिस्तदा शिष्यमाह स्थितं पार्श्वे दृष्ट्वा तीर्थमकर्दमम् अकर्दममिदं तीर्थं भरद्वाजा निशामय रमणीयं प्रसन्नाम्बु सन्मनुष्य मनो यथा न्यस्यतां कलशस्तात् दीयतां वल्कलं मम इदमेवावगाहिष्ये तमसा तीर्थमुत्तमम् एवमुक्तो भरद्राजो वाल्मीकेन महात्मना प्रायच्छत मुनस्तेस्य वल्कलं नियतो गुरुः स शिष्य हस्तादादाय वल्कलं नियतेन्द्रियः विचचारः पश्यस्तत् सर्वतो विपुलं वनं तस्याभ्यासे तु मिथुनं चरन्तमनपायिनं ददर्श भगवांस्तत्र क्रुञ्चयोश्चारुणीस्वनं तस्मात्तु मिथुनादेकं पुमांसं पापनिश्चयः जघानवैरनिलयो निषादस्तस्य पश्यतः तं शोणीतपरीताङ्गं ज्येष्ठमानं महीतले भार्या तु निहतं दृष्ट्वा रुराव करुणां गिरं वियुक्ता पतिनां तेन द्विजेन सहचारिणा ताम्रशीर्षेण मत्तेन पत्रेण सहितेन वै तथाविधं द्विजं दृष्ट्वा निषादेन निपातितं ऋषेर्धामात्मनास्तस्य कारुण्यं समपद्यत ततः करुणवेद्येत्वा दधर्मोयामिति द्विजः निशाम्य रुदतीं क्रौञ्च मिदं वचनमब्रवीत् मा निषाद प्रतिष्ठां त्वा मगमः शाश्वतिः समः यत्क्रौञ्च मिथुनादेक मवधिः काममोहितम् तस्यैत्थं ब्रुवताश्चिन्ता बभूव हृदि वीक्षतः शोकार्तेनास्य सगुणे किमिदं व्याहतं मया चिन्तयन् स महाप्राज्ञश्चकार मतिमान् मतिं शिष्यं चैवाब्रवीत् वाक्य मिदं स मुनिपुङ्गव पादवद्धो क्षरसम्मस्तन्त्रीलयसमन्वितः शोकार्तस्य प्रवृत्तो मे श्लोको भवतु नान्यथा शिष्यस्तु तस्य ब्रुवतो मुनेर्वाक्यमनुत्तमं प्रतिजग्राह सन्तुष्टस्तस्य तुष्टो भवन्मुनिः सोऽभिषेकं ततः कृत्वा तीर्थे तस्मिन् यथाविधि त्वमेव चिन्तयन्यर्थ मुपावर्त तवै मुनिः भरद्वाजस्ततः शिष्यो विनीतः श्रुतवान् गुरुः कलसम्पूर्णमादाय पृष्ठतो नु जगामः स प्रविश्याश्रमपदं शिष्येन सह धर्मविद् उपविष्टः कथाश्चान्याश्चकार ध्यानमास्थितः आजगाम ततो ब्रह्मा लोककर्ता स्वयं प्रभुः चतुर्मुखो महातेजा द्रष्टुं तं मुनिपुङ्गवं वाल्मीकिरथ तं दृष्ट्वा सहसोऽध्याय व्याज्ञतः प्राञ्जलिः प्रयतो भूत्वा तस्थो परमविस्मितः पूजयामास तं देवं पाद्यार्घ्यसनवन्दनैः प्रणम्य विधिवच्चैनं पृष्ट्वा चैव निरामयम् अथोपविश्य भगवान् नासने परमार्चिते वाल्मीकये च ऋषये सन्धिदेशासनं ततः ब्रह्मणा समनुज्ञातं सोऽप्युपाविशदासने उपविष्टे तदा तस्मिन् साक्षाल्लोकपितामहे तद्गतेर्नैव मनसा वाल्मीकिर्ध्यानमास्थितः पापात्मना कृतं कष्टं वैरग्रहणबुद्धिना
यत्तादृशं चारुरवं क्रौञ्चं हन्यादकारणात् शोचन्नेव पुनः क्रौञ्ची मुपश्लोकमिमं जगौ पुनरन्तर्गतमना भूत्वा शोकपरायणः तमुवाच ततो ब्रह्मा प्रहसन् मुनिपुङ्गवं श्लोक एवास्त्वयं बद्धो नात्र कार्यां विचारणा मच्छन्दादेव ते ब्रह्मन् प्रवृत्तेयं सरस्वती रामस्य चरितं कृत्स्नं कुरु ताम्रसिसत्त्वम् धर्मात्मनो भगवतो लोके रामस्य धीमतः वृत्तं कथय धीरस्य यथा ते नारदाच्छ्रुतं रहस्यं च प्रकाशं च यद्वृत्तं तस्य धीमतः रामस्य सह सौमित्रे राक्षसाणां च सर्वसः वेदेह्याश्चैव यद्वृत्तं प्रकाशं यदि वारहः तच्चाप्य विदितं सर्वं विदितं ते भविष्यति न ते वागनृता काव्ये काचिदत्र भविष्यति कुरु राम कथां पुण्यां श्लोकबद्धां मनोरमां यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावत् रामायण कथा लोकेषु प्रचरिष्यति यावद् रामस्य च कथा तत्कृत्वा प्रचरिष्यति तावदूर्ध्वमधश्च त्वं मल्लोकेषु निवस्यसि इत्युक्त्वा भगवान् ब्रह्मा तत्रैवान्तरधीयत ततः स शिष्यो भगवान् मुनिर्विस्मयमाययो तस्य शिष्यास्ततः सर्वे जगहु श्लोकमिमं पुनः मुहुर्मुहुः प्रियमाणः प्राहुश्च वृषविस्मितः समाच्छरैश्चतुर्भिर्यः पादे गीतो महर्षिणः सोऽनुव्याहरणाद्भूयः शोकः श्लोकत्वमागतः तस्य बुद्धिरियं जाता महर्षेर्भावितात्मनः कृत्स्नं रामायणं काव्य मीदृशैः करवाण्यहम् उदारविद्यार्थपदैर्मनोरमेस्तदास्य रामस्य चकार कीर्तिमान् समाक्षरैः श्लोकसतैर्यशस्विनो यशस्करं काव्यमुदारदर्शनः तदुपगतसमाससन्धियोगं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधं निशाम्ययध्यम् तदुपगतसमाससन्धियोगं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधं निशाम्यमध्यम् इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे द्वितीयसर्गः।